नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं शिशुपालवधमहाकाव्यस्य प्रथमसर्गस्य प्रश्नोत्तरस्य तृतीयभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। पुराणे कति श्रुतयः भवन्ति ताः काः। पुराणे 22 श्रुतयः भवन्ति यथा नान्दी, चालनिका, रसा, सुमुखी, चित्रा, विचित्रा, घना, मातंगी, सरसामृता, मधुकरी, मैत्री, शिवा, माधवी, बाला, सारंगरवी, कला, कलरवा, माला, विशाला, जय्या, मात्रा, श्रुति इति। संगीत शास्त्रे कति स्वरः भवन्ति ते के 7 स्वराः भवन्ति यथा षड्ज ऋषभ गांधार मध्यम पंचम धैवत निषादाः। कति ग्रामाः संगीत शास्त्रे भवन्ति ते के 3 ग्रामाः भवन्ति। नन्द्यावर्त, जिमूत, सुभद्रः इति। मूर्छना कति भवन्ति संगीत शास्त्रे 21 मूर्छनाः भवन्ति यथा क्रमात् स्वराणां सप्ताना मारोहश्चावरोहणम्। सा मूर्च्छेत्युच्यते ग्रामस्था एताः सप्त सप्त च। अराविनी, विश्वभूता, चांद्री, हेमा, कपर्दिनी, मैत्री, बार्हस्पता चेता, स्वेकविंशति मूर्छना। कति तानाः भवन्ति 49 49। मूर्छना का स्वराणाम आरोह अवरोह क्रमं वयं मूर्छना इति वदामः। महती कस्याः वीणायाः नाम भवति सरस्वत्याः। सरस्वत्याः वीणायाः नाम किं महती। कः वीणाम् अवादत् नारदः। यथा सरस्वती महती वीणां वादयति तथैव नारदः कां वीणां वादयति तुम्बूरु वीणां। मुहुर्मुहु इत्यस्यार्थः कः वारं वारं वीणां वादयन् आकाशात् कः अवतरत् नारदः। निर्वर्त्य इत्यत्र प्रत्ययः कः ल्यप् प्रत्ययः। अतीन्द्रिय ज्ञान किं परोक्ष ज्ञानम्। अतीन्द्रिय ज्ञान निधिः कः नारदः। नभसदः के देवाः। दैत्यः कः राक्षसः। दैत्य संपदः काः देवैश्वर्यम्। महेन्द्रः कः इन्द्रः। महेन्द्रालयः कः इंद्रपुरी इत्युक्ते अमरावती नगरी। चक्री कः श्रीकृष्णः। कस्य आलयः चारुः आसीत् इन्द्रस्य। नारदं कः नमस्करोत् श्रीकृष्णः। दैत्य संपदं कः व्यनाशयत् श्रीकृष्णः। चक्रधारी कः
श्री कृष्णः इंद्रभवन समानं का आसीत् द्वारकापुर्यां कः प्राविशत् नारदः स्वर्ग समाना पुरी का आसीत् द्वारकापुरी इंद्रस्य पुर्याः नामकीम् अमरावती नारदं प्रत्यावर्त्य श्रीकृष्णः कस्यां पुर्यां प्रवेशम् अकरोत् द्वारकापुर्यां पदम् इत्युक्त किं स्थानं पतत् इत्युक्त किं निष्पतत् अथवा निगीरत् पतंगः कः सूर्यः प्रतिममित्युक्ते किं समानम् अथवा सदृशम् तपोनिधिः कः नारदाः गिरिः कः पर्वतः तडित्वान् कः सागरः जवः कः शीघ्रम् अथवा त्वरितम् अच्युतः कः विष्णुः अथवा श्रीकृष्णः कः पीठादुतिष्ठति चोपविशच्च श्रीकृष्णः अथ शब्दस्य कति अर्थाः भवन्ति ते के त्रयः अर्थाः भवन्ति यथा आरम्भः अनन्तरं मंगलम् इति फणिकः सर्पः फण शब्दस्यार्थः कः फटा पृथिवीं स्वेन फणेन कः धरति वासुकी सर्पः देवकी सूतः कः श्रीकृष्णः सूतः इत्यस्यार्थः कः पुत्रः अपरपक्षे सारथिः श्रीकृष्णस्य सारथी कः दारुकः धाता कः ब्रह्मा पृथिवी केन फणेन अवस्थिता अस्ति वासुकी फणेन गणशब्दस्यार्थः कः समूहः वासुकी कस्मात् कारणात् नमिता अभूत् नारद पाद संस्थापनात् श्रीकृष्णस्य समीपे कः द्वौ पादौ संस्थापयत् नारदः कस्मात् कारणात् पृथिव्याः भारः अधिकः अभवत् नारद पाद प्रक्षेप कारणात् कथं सर्पाः नारदे सगौरव भावं प्राकटयन् फणोन्नमितान् कृत्वा अर्घ्यमित्युक्ते किं पूज्यम् आदिपुरुषः कः श्रीकृष्णः पुराण पुरुषः कः श्रीकृष्णः सपर्या शब्दस्यार्थः कः पूजा अभीप्सवः इत्यस्यार्थः कः अभिलाषुका इत्सवः अपुण्यकृतामित्युक्ते किं पुण्यरहितां पापकृताम् इत्यर्थः अद्य एतावत् पर्यन्तं तृतीय भागस्य विषये वयम् आलोचनां कृतवन्तः श्वः चतुर्थ भागस्य विषये आलोचनां करिष्यामः अतः सर्वेभ्यः धन्यवादाः नमो नमः।